तृतीयोऽध्यायः। अदध्यानम्। ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधरां च पवडीं विद्यामभीतिं वरम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियं देवीं बद्धहिमां सुरत्नमुकुटां वन्दे रविन्दस्थिताम्। ॐ ऋषिर्वाच निहन्यमानं तत्सैन्यम् अवलोक्य महासुरः सेनानीश्चिक्षुरकोपात् ययौ योद्धुमदाम्बिकां स देवीं शरवर्षेण ववर्ष समरे सुरः यदा मेरुश्रीगिरे शृङ्गम् तोयवर्षेण तोयदः तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघान तुरगान् बाणैः यन्तारं चैव याजिनां चिच्छेदज धनुसद्यो ध्वजं चातिसमुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधन्वानमाशुकैः सच्छिन्नधन्वा विरुदो हताशो हतसारथिः अभ्यधावदतां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघानभुजे विसव्ये देवीमप्यतिवेगवान् तस्या खड्गो भुजं प्राप्य पफाल नृपनन्दन ततो जग्राह शूलं स कोपादरुणलोचनः चिक्षेपज ततस्तत्तु भद्रकाल्या महासुरः जाज्वल्यमानं तेजोभिः रविबिम्बमिवाम्बरात् दृष्ट्वा तदा पदच्छूलं देवी शूलममुञ्चत तच्छूलं शतधातेन नीतं स च महासुरः तदेतस्मिन् महावीर्ये महिषस्य च मौपदौ आजगाममगजारूढः चामरस्त्रिदशार्दनः सोऽपि शक्तिममोजाध देव्यास्तामम्बिका द्रुतं हुङ्काराभिहतां भूमौ पादयामास निप्रभाम् भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरशूलं बाणैस्तदपि साच्छिनत तदसिंहसमुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युधे तेनोच्चैस्त्रिदशारिणा युध्यमानौ ततस्थौ तु तस्मान्नागान् महीङ्गतौ युयुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात्खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरः चामरस्य पृथक्कृतम् उदग्रश्चरणे देव्या शिरा वृक्षादिभिर्हतः दन्तमुट्टीतलैश्चैव करालश्च निपातितः देवी क्रुद्धा गदापादैः चूर्णयामास चोद्धतं वाष्कलं बिन्दिपालेन बाणैस्ताम्रं तथान्तकम् उग्रास्यमुग्रवीर्यञ्च तथैव च महासुरं हनुम त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडालस्यासिना कायात् पादयामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरैर्निन्येयमक्षयम् एवं संक्षीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् कांसितुण्डप्रहारेण खुरक्षेपेस्तदा परान् लाङ्गूलस्थाडिदांश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन कांश्चिदपरान् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पादयामास भूतले निपात्य प्रमथानीकम् अभ्यधावदसोऽसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः खुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वतानुच्चान् चिक्षेप च ननाद च वेगभ्रमणविक्षुण्णा महीतस्य विशीर्यत लाङ्गूलेन हतश्चाब्दिः प्लावयामास सर्वतः विभिन्नाश्च खण्डं खण्डं ययुर्घनाः श्वासानिलास्ताशदशो निपेतुर्नभसो जनाः इति क्रोधसमाध्वातम् आपतन्तमहासुरं दृष्ट्वा सा चण्डिका कोपं
तद्वधाय तदाकरोत् साक्षित्वा तस्य वै पाशं तं बबन्ध महासुरं तत्याज माहिषं रूपं सोऽपि बद्धो महामृदे तदसिंहो भवत्सद्यो यावत् तस्याम्बिका शिरः छिनति तावत् पुरुषः खड्गपाणिरदृश्यत तद एवाशु पुरुषं देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्धं तद सोऽभून्महागजः करेण च महासिंहं तं चकर्ष जगर्जज कर्षतस्तु करं देवी खड्गेन निरकृन्दत ततो महासुरो भूयो माहिषं वपुरा स्थितः तथैव शोभयामास त्रैलोक्यं सचराचरम् तदक्रुद्धा जगन्माता चण्डिका पानमुत्तमं पपौ पुनः पुनश्चैव जहासारुणलोचना ननुर्द चासुरस्वपि बलवीर्यमदोद्धतः विषाणाभ्यां चिक्षेप चण्डिकां प्रतिभूतरान् सा च तान् प्रहितांस्तेन चूर्णयन्ती शरोत्करैः उवाच तं मदोद्धूत मुहरागाकुलाक्षरम् देव्युवाच गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहं मया त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् तदसोऽपि पदाक्रान्तः तया निजमुखात् ततः अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्चित्वा निपातितः ततोहाहाकृतं सर्वं दैत्यसैन्यं ननाशतत प्रहर्षं च परं जग्मुः सकला देवतागणाः तुष्टुवुस्तां सुरादेवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपदयो न नृदुश्चाप्सरोगणाः ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिये मन्वन्तरे देवी माहात्म्ये महिषासुरवधो नाम तृतीयोऽध्यायः।